श्रीविद्या कवचं देव्युवाच ॐ देवदेव महादेव भक्तानां प्रीतवर्धनं सूचितं यन्महादेव्या कवचं कथयस्व मे। महादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देवदुर्लभं न प्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदं। कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्ययः छन्दः पङ्क्तिः समुद्रष्टं देवी त्रिपुरसुन्दरी धर्मार्थकाममोक्षाणां विनियोगस्तु साधने। वाग्भवः कामराज स्वशक्तिबीजं सुरेश्वरी। ऐं वाग्भवः पातु शीर्षे मां क्लीं कामराजस्तथा हृदि सौः शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः। ऐं श्रीं सौः वदने पातु बाला मां सर्वसिद्धये। हसं हसकलरीं हसौः पातु भैरवी कण्ठदेशतः सुन्दरी नाभिदेशे च शीर्षे कामकलशदा भ्रूनाशयोरन्तराले महात्रिपुरसुन्दरी। ललाटे शुभगा पातु भगा मां कण्ठदेशतः भगोदया च हृदये उदरे भगशर्पिणी। भागमालानाभिदेशे लिङ्गे पातु मनोभवा गुह्ये पातु महादेवी राजराजेश्वरी शिवा। चैतन्यरूपिणी पातु पादयोर्जगदम्बिका नारायणी सर्वगात्रे सर्वकार्ये शुभं करी। ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा पश्चिमे पातु वाराही उत्तरे तु महेश्वरी। आग्नेयां पातु कौमारी महालक्ष्मीस्तु नैऋते। वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके। जले पातु महामाया पृथिव्यां सर्वमङ्गला। आकाशे पातु वरदा सर्वत्र भुवनेश्वरी। इदं तु कवचं देव्या देवानामपि दुर्लभं पठेत् प्रातः समुत्थाय शुचिः प्रयतमानसः। नाधयो व्याध्यस्तत्य न भयं न क्वचित् भवेत् न च मारी भयं तस्य पातकानां भयं तथा। नादारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च गच्छेत् शिवपुरं देवी। सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत् सदा शनाप्नोति फलं तस्य प्राप्नुयाच्छस्त्रघातनम्। सिद्धयामले श्रीविद्या कवचं सम्पूर्णम्। विद्या कवचं देव्युवाच ॐ देवदेव महादेव भक्तानां प्रीतवर्धनं सूचितं यन्महादेव्या कवचं कथयस्व मे। महादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देव
देवदुर्लभं न प्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदं कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्यया छन्दः पङ्क्तिः समुद्रष्टं देवी त्रिपुरसुन्दरी धर्मार्थकाममोक्षाणां विनियोगस्तु साधने वाग्भवः कामराज स्वशक्तिबीजं सुरेश्वरी ऐं वाग्भवः पातु शीर्षे मां क्लीं कामराजस्तथा हृदि सौः शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः ऐं श्रीं सौः वदने पातु बाला मां सर्वसिद्धये हसं हसकलरीं हसौः पातु भैरवी कण्ठदेशतः सुन्दरी नाभिदेशे च शीर्षे कामकलशदा भ्रूनाशयोरन्तराले महात्रिपुरसुन्दरी ललाटे शुभगा पातु भगा मां कण्ठदेशतः भगोदया च हृदये उदरे भगशर्पिणी भागमालानाभिदेशे लिङ्गे पातु मनोभवा गुह्ये पातु महादेवी राजराजेश्वरी शिवा चैतन्यरूपिणी पातु पादयोर्जगदम्बिका नारायणी सर्वगात्रे सर्वकार्ये शुभं करि ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा पश्चिमे पातु वाराही उत्तरे तु महेश्वरी आग्नेयां पातु कौमारी महालक्ष्मीस्तु नैऋते वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके जले पातु महामाया पृथिव्यां सर्वमङ्गला आकाशे पातु वरदा सर्वत्र भुवनेश्वरी इदं तु कवचं देव्या देवानामपि दुर्लभं पठेत् प्रातः समुत्थाय शुचिः प्रयतमानसः नाधायो व्याध्यस्तत्य न भयं न क्वचित् भवेत् न च मारी भयं तस्य पातकानां भयं तथा नादारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च गच्छेच्छिवपुरं देवी सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत् सदा शनाप्नोति फलं तस्य प्राप्नुयाच्छस्त्रघातनं सिद्धयामले श्रीविद्या कवचं सम्पूर्णं विद्या कवचं देव्युवाच ॐ देवदेव महादेव भक्तानां प्रीतवर्धनं सूचितं यन्महादेव्या कवचं कथयस्व मे महादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देवदुर्लभं न प्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदं कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्यया छन्दः पङ्क्तिः समुद्रष्टं देवी त्रिपुरसुन्दरी धर्मार्थकाममोक्षाणां विनियोगस्तु साधने वाग्भवः
भवः कामराज स्वशक्तिबीजं सुरेश्वरी ऐं वाग्भवः पातु शीर्षे मां क्लीं कामराजस्तथा हृदि सौः शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः ऐं श्रीं सौः वदने पातु बाला मां सर्वसिद्धये हसं हसकलरीं हसौः पातु भैरवी कण्ठदेशतः सुन्दरी नाभिदेशे च शीर्षे कामकलशदा भ्रूनाशयोरन्तराले महात्रिपुरसुन्दरी ललाटे शुभगा पातु भगा मां कण्ठदेशतः भगोदया च हृदये उदरे भगशर्पिणी भागमालानाभिदेशे लिङ्गे पातु मनोभवा गुह्ये पातु महादेवी राजराजेश्वरी शिवा चैतन्यरूपिणी पातु पादयोर्जगदम्बिका नारायणी सर्वगात्रे सर्वकार्ये शुभं करि ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा पश्चिमे पातु वाराही उत्तरे तु महेश्वरी आग्नेयां पातु कौमारी महालक्ष्मीस्तु नैऋते वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके जले पातु महामाया पृथिव्यां सर्वमङ्गला आकाशे पातु वरदा सर्वत्र भुवनेश्वरी इदं तु कवचं देव्या देवानामपि दुर्लभं पठेत् प्रातः समुत्थाय शुचिः प्रयतमानसः नाधयो व्याध्यस्तत्य न भयं न क्वचित् भवेत् न च मारी भयं तस्य पातकानां भयं तथा नादारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च गच्छेच्छिवपुरं देवी सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत् सदा शनाप्नोति फलं तस्य प्राप्नुयाच्छस्त्रघातनं सिद्धयामले श्रीविद्या कवचं सम्पूर्णम् विद्या कवचं देव्युवाच ॐ देवदेव महादेव भक्तानां प्रीतवर्धनं सूचितं यन्महादेव्या कवचं कथयस्व मे महादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देवदुर्लभं न प्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदं कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्ययः छन्दः पङ्क्तिः समुद्रष्टं देवी त्रिपुरसुन्दरी धर्मार्थकाममोक्षाणां विनियोगस्तु साधने वाग्भवः कामराज स्वशक्तिबीजं सुरेश्वरी ऐं वाग्भवः पातु शीर्षे मां क्लीं कामराजस्तथा हृदि सौः शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः ऐं श्रीं सौः वदने पातु बाला मां सर्वसिद्धये हसं हसकलरीं हसौः पातु भैरवी कण्ठदेशतः सुन्दरी
नाभिदेशे च शीर्षे कामकलशदा भ्रूनाशयोरन्तराले महात्रिपुरसुन्दरी ललाटे शुभगा पातु भगा मां कण्ठदेशतः भगोदया च हृदये उदरे भगशर्पिणी भागमालानाभिदेशे लिङ्गे पातु मनोभवा गुह्ये पातु महादेवी राजराजेश्वरी शिवा चैतन्यरूपिणी पातु पादयोर्जगदम्बिका नारायणी सर्वगात्रे सर्वकार्ये शुभं करि ब्रह्माणि पातु मां पूर्वे दक्षिणे वैष्णवी तथा पश्चिमे पातु वाराही उत्तरे तु महेश्वरी आग्नेयां पातु कौमारी महालक्ष्मीस्तु नैऋते वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके जले पातु महामाया पृथिव्यां सर्वमङ्गला आकाशे पातु वरदा सर्वत्र भुवनेश्वरी इदं तु कवचं देव्या देवानामपि दुर्लभं पठेत् प्रातः समुत्थाय शुचिः प्रयतमानसः नाधायो व्याध्यस्तत्य न भयं न क्वचित् भवेत् न च मारी भयं तस्य पातकानां भयं तथा नादारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च गच्छेत् शिवपुरं देवी सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत् सदा शनाप्नोति फलं तस्य प्राप्नुयात् शस्त्रघातनं सिद्धयामले श्रीविद्या कवचं सम्पूर्णं विद्या कवचं देव्युवाच ॐ देवदेव महादेव भक्तानां प्रीतवर्धनं सूचितं यन्महादेव्या कवचं कथयस्व मे महादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देवदुर्लभं न प्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदं कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्ययः छन्दः पङ्क्तिः समुद्रष्टं देवी त्रिपुरसुन्दरी धर्मार्थकाममोक्षाणां विनियोगस्तु साधने वाग्भवः कामराज स्वशक्तिबीजं सुरेश्वरी ऐं वाग्भवः पातु शीर्षे मां क्लीं कामराजस्तथा हृदि सौः शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः ऐं श्रीं सौः वदने पातु बाला मां सर्वसिद्धये हसं हसकलरीं हसौः पातु भैरवी कण्ठदेशतः सुन्दरी नाभिदेशे च शीर्षे कामकलशदा भ्रूनाशयोरन्तराले महात्रिपुरसुन्दरी ललाटे शुभगा पातु भगा मां कण्ठदेशतः भगोदया च हृदये उदरे भगशर्पिणी भागमालानाभिदेशे लिङ्गे पा
पातु मनोभवा गुह्ये पातु महादेवी राजराजेश्वरी शिवा चैतन्यरूपिणी पातु पादायोर्जगदम्बिका नारायणी सर्वगात्रे सर्वकार्ये शुभं करि ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा पश्चिमे पातु वाराही उत्तरे तु महेश्वरी आग्नेयां पातु कौमारी महालक्ष्मीस्तु नैऋते वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके जले पातु महामाया पृथिव्यां सर्वमङ्गला आकाशे पातु वरदा सर्वत्र भुवनेश्वरी इदं तु कवचं देव्या देवानामपि दुर्लभं पठेत् प्रातः समुत्थाय शुचिः प्रयतमानसः नाधयो व्याध्यस्तत्य न भयं न क्वचित् भवेत् न च मारी भयं तस्य पातकानां भयं तथा नादारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च गच्छेत् शिवपुरं देवी सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत् सदा शनाप्नोति फलं तस्य प्राप्नुयाच्छस्त्रघातनं सिद्धयामले श्रीविद्या कवचं सम्पूर्णं विद्या कवचं देव्युवाच ॐ देवदेव महादेव भक्तानां प्रीतवर्धनं सूचितं यन्महादेव्या कवचं कथयस्व मे महादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देवदुर्लभं न प्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदं कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्ययः छन्दः पङ्क्तिः समुद्रष्टं देवी त्रिपुरसुन्दरी धर्मार्थकाममोक्षाणां विनियोगस्तु साधने वाग्भवः कामराज स्वशक्तिबीजं सुरेश्वरी ऐं वाग्भवः पातु शीर्षे मां क्लीं कामराजस्तथा हृदि सौः शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः ऐं श्रीं सौः वदने पातु बाला मां सर्वसिद्धये हसं हसकलरीं हसौः पातु भैरवी कण्ठदेशतः सुन्दरी नाभिदेशे च शीर्षे कामकलशदा भ्रूनाशयोरन्तराले महात्रिपुरसुन्दरी ललाटे शुभगा पातु भगा मां कण्ठदेशतः भगोदया च हृदये उदरे भगशर्पिणी भागमालानाभिदेशे लिङ्गे पातु मनोभवा गुह्ये पातु महादेवी राजराजेश्वरी शिवा चैतन्यरूपिणी पातु पादायोर्जगदम्बिका नारायणी सर्वगात्रे सर्वकार्ये शुभं करि ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा पश्चिमे पातु वाराही उत्तरे तु महेश्वरी आग्नेयां पातु कौमारी महालक्ष्मीस्तु नैऋते वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके जले पातु महामाया पृथिव्यां सर्वमङ्गला
मङ्गला आकाशे पातु वरदा सर्वत्र भुवनेश्वरी इदं तु कवचं देव्या देवानामपि दुर्लभं पठेत् प्रातः समुत्थाय शुचिः प्रयतमानसः नाधायो व्याध्यस्तत्य न भयं न क्वचित् भवेत् न च मारी भयं तस्य पातकानां भयं तथा नादारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च गच्छेच्छिवपुरं देवी सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत् सदा शनाप्नोति फलं तस्य प्राप्नुयाच्छस्त्रघातनं सिद्धयामले श्रीविद्या कवचं सम्पूर्णं विद्या कवचं देव्युवाच ॐ देव महादेव भक्तानां प्रीतवर्धनं सूचितं यन्महादेव्या कवचं कथयस्व मे महादेव उवाच शृणु देवि प्रवक्ष्यामि कवचं देवदुर्लभं न प्रकाश्यं परं गुह्यं साधकाभीष्टसिद्धिदं कवचस्य ऋषिर्देवी दक्षिणामूर्तिरव्ययः छन्दः पङ्क्तिः समुद्रष्टं देवी त्रिपुरसुन्दरी धर्मार्थकाममोक्षाणां विनियोगस्तु साधने वाग्भवः कामराज स्वशक्तिबीजं सुरेश्वरी ऐं वाग्भवः पातु शीर्षे मां क्लीं कामराजस्तथा हृदि सौः शक्तिबीजं सदा पातु नाभौ गुह्ये च पादयोः ऐं श्रीं सौः वदने पातु बाला मां सर्वसिद्धये हसं हसकलरीं हसौः पातु भैरवी कण्ठदेशतः सुन्दरी नाभिदेशे च शीर्षे कामकलशदा भ्रूनाशयोरन्तराले महात्रिपुरसुन्दरी ललाटे शुभगा पातु भगा मां कण्ठदेशतः भगोदया च हृदये उदरे भगशर्पिणी भागमालानाभिदेशे लिङ्गे पातु मनोभवा गुह्ये पातु महादेवी राजराजेश्वरी शिवा चैतन्यरूपिणी पातु पादयोर्जगदम्बिका नारायणी सर्वगात्रे सर्वकार्ये शुभं करि ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा पश्चिमे पातु वाराही उत्तरे तु महेश्वरी आग्नेयां पातु कौमारी महालक्ष्मीस्तु नैऋते वायव्यां पातु चामुण्डा इन्द्राणी पातु ईशके जले पातु महामाया पृथिव्यां सर्वमङ्गला आकाशे पातु वरदा सर्वत्र भुवनेश्वरी इदं तु कवचं देव्या देवानामपि दुर्लभं पठेत् प्रातः समुत्थाय शुचिः प्रयतमानसः नाधायो व्याध्यस्तत्य न भयं न क्वचित् भवेत् न च मारी भयं तस्य पातकानां भयं तथा नादारिद्र्यवशं गच्छेत् तिष्ठेन्मृत्युवशेन च गच्छेच्छिवपुरं देवी सत्यं सत्यं वदाम्यहम् इदं कवचमज्ञात्वा श्रीविद्यां यो जपेत्
जपेत् सदा शनाप्नोति फलं तस्य प्राप्नुयाच्छस्त्रघातनं सिद्धयामले श्रीविद्याकवचं सम्पूर्णम्।